ओम श्री गणेशाय नमः। श्री आदित्याय नमः। अथ श्री आदित्य हृदय स्तोत्रम् विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धो सर्वत्र जय सिद्धो च विनियोगः। ओम ततो युद्ध परिश्रान्तं समरे चिन्तय स्थितं रावणं चाग्रतो दृष्टा युद्धाय समुपस्थितां देवतैश्च समागम्यं दुष्टमभ्यागतो रणम् उपगम्याववृद्राम अगस्त्यो भगवस्तदा रामं रामं महाबाहो शृणु गुह्यां सनातनम् येन सर्वा नरीन् वत्स समरे विजयस्यसे। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्तानं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्रेषः तेजस्वी रश्मिभावनः एवं देवासुरगणान् लोकान् पाति गवस्थितिभिः एषं ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो पांपतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहनि प्रजाप्राणं ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूखा गवस्तिमान् सुवर्णसदृशो भानुर् हिरण्यरेतादिवाकरः हरिदस्वः सहचार्ति सप्तसप्तिमरीचिमान् तिमिरतो मथनं शम्भुर् दुष्टा मार्कण्डयो शुभान् हिरण्यगर्भः शिशिरस्तनो नो हस्करो रविः अग्निगर्भेदितः पुत्रः शङ्खः शिशिरानासनः व्योमनाथस्तमो भेदी ऋग्यजुसामपारगः धनवृष्टिरपां मित्रो विन्ध्यविथिलपङ्गवम् आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभक्भावनः तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते।
नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्यप्रबोधाय प्रचंडाय नमोस्तुते। ब्रह्मेशानाच्युतिसाय सूरायादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने। कृतघ्नाय देवाय ज्योतिखांपतये नमः। तप्तचामीकराभाय हृदये विश्वकर्मणे। नमस्तोमि विघ्नाय रुचये लोकसाक्षिणे। न सयत्शेषविभूतं तमेवं सृजति प्रभो। पायत्येष तपयेष वर्षत्येष गवस्तिभिः। एषः सप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एषं चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। देवाश्चक्रवस्तैश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः काञ्चिन् नावसीदति राघव। पूज्यस्येव नैवेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणत्रिजपत्वा युद्धेषु विजेष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जह्यसि। एवमुक्ता ततोऽगस्त्यो जगामं स यथागतम्। एतच्चुत्वा महातेजा नष्टशोकोऽभवत्तदा। धारयामास सुप्रीतो राघवः प्रेतात्मवान्। आदित्यं प्रेक्ष्य जपद्वेदं परं हर्षमवाप्नवान्। त्रिराचर्यं शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतम्। सर्वे तन्महता कृतयस्तस्य वधेऽभवत्। अथ रविर्विन्दनिरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः। निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ओम जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगत्य प्रोक्तमादित्य हृदय स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। श्री आदित्याय नमः। अथ श्री आदित्य हृदय स्तोत्रम् विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः
आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धो सर्वत्र जयसिद्धो च विनियोगः। ॐ ततो युद्धपरिश्रान्तं समरे चिन्तयस्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां देवतैश्च समागम्यं दुष्टमभ्यागतो रणम् उपगम्याववृद्राम अगस्त्यो भगवस्तदा रामं रामं महाबाहो शृणु गुह्यां सनातनं येन सर्वा नरीन् वत्स समरे विजयस्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्तानं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्रेषः तेजस्वी रश्मिभावनः एवं देवासुरगणान् लोकान् पाति गवस्थितिभिः एषं ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो पांपतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहनि प्रजाप्राणं ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूखा गवस्तिमान् सुवर्णसदृशो भानुर् हिरण्यरेतादिवाकरः हरिदस्वः सहचार्ति सप्तसप्तिमरीचिमान् तिमिरतो मथनं शम्भुर् दुष्टा मार्कण्डयो शुभान् हिरण्यगर्भः शिशिरस्तनो नो हस्करो रविः अग्निगर्भेदितः पुत्रः शङ्खशिशिरानासनः व्योमनाथस्तमो भेदी ऋग्यजुसामपारगः धनवृष्टिरपां मित्रो विन्ध्यविथिलपङ्गवम् आतपी मण्डलीवृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभक्भावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो
आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्यप्रबोधाय प्रचंडाय नमोस्तुते। ब्रह्मेशानाच्युतिसाय सूरायादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने। कृतघ्नाय देवाय ज्योतिखांपतये नमः। तप्तचामीकराभाय हृदये विश्वकर्मणे। नमस्तोमि विघ्नाय रुचये लोकसाक्षिणे। न सयत्शेषविभूतं तमेवं सृजति प्रभु। पायत्येष तपयेष वर्षत्येष गवस्तिभिः। एषः सप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एषं चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। देवाश्चक्रवस्तैश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः काञ्चिन् नावसीदति राघव। पूज्यस्येव नैवेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणत्रिजपत्वा युद्धेषु विजेष्यसि। अस्मिन् क्षणे महाबाहो रावणं तव जह्यसि। एवमुक्ता ततोऽगस्त्यो जगामं स यथागतम्। एतच्चुत्वा महातेजा नष्टशोकोऽभवत्तदा। धारयामास सुप्रीतो राघवः प्रेतात्मवान्। आदित्यं प्रेक्ष्य जपद्वेदं परं हर्षमवाप्नवान्। त्रिराचर्यं शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतम्। सर्वे तन्महता हृतयस्तस्ववधेऽभवत्। अथ रविर्विन्दनिरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः। निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ओम जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगत्य प्रोक्तमादित्य हृदय स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। श्री आदित्याय नमः। अथ श्री आदित्य हृदय स्तोत्रम् विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः। आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धो सर्वत्र जय सिद्धो च विनियोगः। ओम ततो युद्ध परिश्रान्तं समरे चिन्तय स्थितम्।
रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् देवतैश्च समागम्य दुष्टमभ्यागतो रणम् उपगम्याववृद्राम अगस्त्यो भगवस्तदा रामं रामं महाबाहो शृणु गुह्यां सनातनम् येन सर्वा नरीन् वत्स समरे विजयस्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्ववस्थानं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्रेषः तेजस्वी रश्मिभावनः एवं देवासुरगणान् लोकान् पाति गवस्थितिभिः एषं ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो पांपतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहनि प्रजाप्राणं ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूखा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः हरिदस्वः सहस्रार्ति सप्तसप्तिमरीचिमान् तिमिरतो मथनं शम्भुर्दुष्टा मार्कण्डयो शुभान् हिरण्यगर्भः शिशिरस्तनो नो हस्करो रविः अग्निगर्भेदितः पुत्रः शङ्खशिशिरानासनः व्योमनाथस्तमो भेदी ऋग्यजुसामपारगः धनवृष्टिरपां मित्रो विन्ध्यविथिलपङ्गवम् आतपी मण्डलीवृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभक्भावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्यप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतिसाय सूरायादित्यवर्चसे
भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने। कृतघ्नाय देवाय ज्योतिखांपतये नमः। तप्तचामीकराभाय हृदये विश्वकर्मणे। नमस्तोमि विघ्नाय रुचये लोकसाक्षिणे। न सयत्शेषविभूतं तमेवं सृजति प्रभु। पायत्येष तपयेष वर्षत्येष गवस्तिभिः। एषः सप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एषं चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। देवाश्चक्रवस्तैश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः काञ्चिन् नावसीदति राघव। पूज्यस्येव नैवेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणत्रिजपत्वा युद्धेषु विजेष्यसि। अस्मिन् क्षणे महाबाहो रावणं तव जह्यसि। एवमुक्ता ततोऽगस्त्यो जगामं स यथागतम्। एतच्चुत्वा महातेजा नष्टशोकोऽभवत्तदा। धारयामास सुप्रीतो राघवः प्रेतात्मवान्। आदित्यं प्रेक्ष्य जपद्वेदं परं हर्षमवाप्नवान्। त्रिराचर्यं शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतम्। सर्वे तन्महता हृतयस्तस्ववधेऽभवत्। अथ रविर्विन्दनिरीक्ष्य रामम् उदितमनः परमं प्रहस्यमाणः। निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ओम जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगत्य प्रोक्तमादित्य हृदय स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। श्री आदित्याय नमः। अथ श्री आदित्य हृदय स्तोत्रम विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः। आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धो सर्वत्र जय सिद्धो च विनियोगः। ओम ततो युद्ध परिश्रान्तं समरे चिन्तयस्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां। देवतैश्च समागम्यं दुष्टमभ्यागतो रणम्। उपगम्याववृद्राम अगस्त्यो भगवस्तदा।
रामं रामं महाबाहो शृणु गुह्यां सनातनं येन सर्वा नरीन् वत्स समरे विजयस्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्तानं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्रेषः तेजस्वी रश्मिभावनः एवं देवासुरगणान् लोकान् पाति गवस्थितिभिः। एषं ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो पांपतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहनि प्रजाप्राणं ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्ति सप्तसप्तिमरीचिमान् तिमिरतो मथनं शम्भुर्दुष्टा मार्कण्डयो सुवान्। हिरण्यगर्भः शिशिरस्तनो नो हस्करो रविः अग्निगर्भेदितः पुत्रः शङ्खः शिशिरानासनः। व्योमनाथस्तमो भेदी ऋग्यजुसामपारगः धनवृष्टिरपां मित्रो विन्ध्यविथिलपङ्गवम्। आतपी मण्डलीवृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणां मधिपो विश्वभक्भावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्यप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतिसाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिखां पतये नमः।
तप्तचामीकराभाय हृदये विश्वकर्मणे नमस्तोमि विघ्नाय रुचये लोकसाक्षिणे न सयत्शेषविभूतं तमेवं सृजति प्रभु पायत्येष तपयेष वर्षत्येष गवस्तिभिः एषः सप्तेषु जागर्ति भूतेषु परिनिष्ठितः एषं चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्चक्रवस्तैश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः काञ्चिन् नावसीदति राघव पूज्यस्येव नैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणत्रिजपत्वा युद्धेषु विजयेष्यसि अस्मिन् क्षणे महाबाहो रावणं तव जह्यसि एवमुक्ता ततोऽगस्त्यो जगामं स यथागतम् एतच्चुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रेतात्मवान् आदित्यं प्रेक्ष्य जपद्वेदं परं हर्षमवाप्नवान् त्रिराचर्यं शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतम् सर्वे तन्महता वृतयस्तस्ववधेऽभवत् अथ रविर्विन्दनिरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ओम जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगत्य प्रोक्तमादित्य हृदय स्तोत्रम संपूर्णम्।